तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारिवरिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि बुद्धिर्बलमिशोधैर्यं निर्भयत्वपरोधता अजाड्यं वाक्पटुत्वञ्च हनुमस्मरणात्मने श्रीगुरुचरण सरोजरज निजमनमुकुरसुधाकरं वर्णौ रघुवरविमलयनामोदायकफलचारिणी बुद्धिर्घटं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य दीर्घत्राद्यापारिषद्यापरष्टनं विघ्नं विघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ये मौनमहर्वशं पराशरात्मजं वन्दे सुररामं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये व्यासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे आत्मवान् गोविदक्रोधो गिरिमान् घोरसूयकः तस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एकमिच्छाम्यहं श्रोतुं परं कौतूहलं मे अहच्चेत्त्वं सहस्रोऽपि दातुमेकमभिनन्दनं सुखादेतद्विलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयेतामिति चामुण्ड्या प्रवृष्टो वाक्यमब्रवीत् बहवो श्यामः पुष्पादैर्युक्तश्रूयतां नरः इष्टात्मं शक्रमो रामो नामनयेतः महावीर्यो बुद्धिमान् बुद्धिमान् नीतिमान् भाग्ये श्रीमान् शत्रुनिवर्तनः विपुलांशो महास्य वानरः सख्यं रामेण रामायावेदितं सर्वं प्रणयादुःखितेन च प्रतिज्ञातं च रामेण तदा वायुमहं प्रति वायुरश्च मलं तत्र कथयामास वानरः सुग्रीवशक्तितश्चासीत् नित्यं नीरेण राघवे राघवप्रत्ययार्थं तु दुन्दुभेकायमुत्तमम् दर्शयामास सुग्रीवो महाभारतसन्निवम् उस्मयित्वा महाबाहू मादान्वित्तेन चित्तेपा सम्पूर्णमण्डलयोजनम् विवेकपुरस्कारां सप्तैकेन महेशुना गिरिं प्रसादलं चैवान्यमहात्मानं कृत्वा रामं प्रदर्शिनम् यदेन
समुद्रवचनाच्चैव नरञ्जेतुमकारेण तेरकावयेन्नन्तां मत्वा रावणवाहने रामसीतामनुप्राप्या रामप्रिया भवामः रामवाचकौरामामृतसंजनसंसदे अमृतमाना साधीरा विवेकधरन्सदे ततो विवचना सीतां ज्ञात्वा विरकल्पता अहोरामस्तं प्रविष्टा पूजितसीमापरा तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं गुणैर्युक्तं प्रियं दशरथस्तुतं प्रकृतीनां विधैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तं यक्षत्रिक्षामहीपतिः तस्याभिषेकसम्मानात् पुष्पाभार्यानहेतैः पूर्वं दत्तारादेवी वरमेण मया तथा रामस्य वरदस्याभिषेचनं ससत्यवचनाच्चैव धर्ममार्गेण संयतः निवासयामासं रामं दशरथप्रियं सजगामरप्रिया परिज्ञामन्वालयम् पितुर्वचननिर्देशात् कैकेय्याप्रियकारणात् संव्रजन्तं प्रियो भ्रातो लक्ष्मणो जगानायनं वन्दे श्रीमन्नारायण रामानुजलिभ्यो नमः। ॐ अस्मद्गुरुभ्यो नमः। हरिः ॐ। श्रीश्रीशैलयापात्रं श्रीवद्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यरामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामो मध्यमाम् अस्मदाचार्य Lewan.